अथ यन्त्रिका पद्धतिः। उदग्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उपर्यपि पदं विष्णोः प्रत्यादिष्टप्रसाधनम्। उदग्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उपर्यपि पदं विष्णोः प्रत्यादिष्टप्रसाधनम्। प्रसभं प्रतिरुध्य कण्टकादीन् भवति शौरिपदाम्बुजादधस्तात् चरणावनि धारयत्यमुष्मिन् उचिदच्छायमुपर्यपि प्रतीकम्। मुरभिन्मणिपादुके त्वदीयाम् अनघामङ्गुलियन्त्रिकामवैमि स्वयमुन्नमितां प्रदेशिनीं ते परमं दैवतमेकमित्युच्यन्तीम्। स्वदते मणिपादुके त्वदीया पदशाखायुगयन्त्रिका विचित्रा परमं पुरुषं प्रकाशयन्ती प्रणवस्येव परेयमर्धमात्रा। अनुयातमनोरथा मुरारेः भवती केलिरथ श्रियं दधाति चरणावनि यन्त्रिका तवैषात् अनुते कुबरसम्पदं पुरस्तात्। शङ्के भवत्या शुभकं प्रतीकं रङ्गेशपादाङ्गुलिसङ्ग्रहार्थं त्राणाय पादावनिविष्टपानाम् आज्ञाकरीमङ्गुलिमुद्रिकां ते अलङ्कृतं कर्णिकयोपरिष्टात् उदग्रनालं तव यन्त्रिकांशं पद्मापतेः पादसरोजलक्ष्म्याः प्रत्येमि पादावनि केलिपद्मम्। उपरि विनिहितस्य केशवाङ्ग्रेः उपरि पदावनि यन्त्रिकात्मिका त्वम् इति तव महिमा लघूकरोति प्रणतसुरेश्वर शेखरादिरोहम्। नित्यं पदावनि निबद्ध किरीटशोभं पद्मालया परिचितं पदमुद्वहन्त्याः अङ्गीकरोति रुचिमङ्गुलियन्त्रिका ते साम्राज्यसम्पदनुरूपमिवातपत्रम्। प्रथमा कलेव भवति चरणावनि भाति रङ्गचन्द्रमसः शृङ्गोन्नतिरिव यत्र श्रियं विभावयति यन्त्रिका योगः। प्रथमा कलेव भवति चरणावनि भाति रङ्गचन्द्रमसः शृङ्गोन्नतिरिव यत्र श्रियं विभावयति यन्त्रिका योगः। इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे यन्त्रिका पद्धतिः षट्विंशी।